श्रीशालग्रामस्तोत्रम्। श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकं वैदेही मुखपद्मलुब्धमधुपं पौलस्त्वसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरं शत्रुघ्नेन हनुमता च भरते नासेवितं राघवं। जयति जनकपुत्री लोकभरत्री नितान्तं जयति जयति रामः पुण्यपुञ्जस्वरूपः जयति शुभराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मज्ञाता अयोध्या। ओम अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः। श्रीशालग्रामस्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवार्चनमनुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवी देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारी पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शंख मध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्रांकितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां गपोहति। अग्निष्टोम सहस्राणि वाजपेय शतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्य भक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना वह्निदग्ध्यास्तथैव च शालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणां तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं न च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वं सौख्यं ददाति च। वासुदेवस्य चिह्नाति दृष्ट्वा पापः प्रमुच्यते। श्रीधर सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितः। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णां पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तोरणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं।
पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाविन्दुर हत्याकोटिविनाशनः तस्मात् सम्पूजये ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजान्मनुक्रमात् कोट्यो हि ब्रह्महत्यानां मगम्यागम्य कोटयः ताः सर्वा नाशयमायन्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ विन्दुनिपातनात् अथ श्री तुलसी स्तोत्र जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणि नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापदिभ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरे नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ते सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या न परं किञ्चिद् दैवतं जगति तले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ते सततं यतः अतस्तामर्चल्ये लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिने इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनेस्तुलसीदले तुलसी श्रीर्महालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया लक्ष्मी प्रिय सखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्ति मन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा
सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् यो धीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकं वैदेही मुखपद्मलुब्धमधुपं पौलस्त्वसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरं शत्रुघ्नेन हनुमता च भरते नासेवितं राघवं जयति जनकपुत्री लोकभरत्री नितान्तं जयति जयति रामः पुण्यपुञ्जस्वरूपः जयति शुभराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मज्ञाता अयोध्या। ओम अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवार्चनमनुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवी देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारी पापहारी नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां गपोहति। अग्निष्टोम सहस्राणि वाजपेय शतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना वह्निदग्ध्यास्तथैव च शालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणां तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं न च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वं सौख्यं ददाति च। वासुदेवस्य चिह्नाति दृष्ट्वा पापः प्रमुच्यते श्रीधर सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितः। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णां पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तोरणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं।
वाम पार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाविन्दुर हत्याकोटिविनाशनः तस्मात् सम्पूजये ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजान्मनुक्रमात् कोट्यो हि ब्रह्महत्यानां मगम्यागम्य कोटयः ताः सर्वा नाशयमायन्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ विन्दुनिपातनात् अथ श्री तुलसी स्तोत्र जगद्धात्रे नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणि नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापदिभ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरे नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ते सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या न परं किञ्चिद् दैवतं जगति तले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ते सततं यतः अतस्तामर्चल्ये लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिने इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनेस्तुलसीदले तुलसी श्रीर्महालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया लक्ष्मी प्रिय सखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्ति मन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः
जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् यो धीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकं वैदेही मुखपद्मलुब्धमधुपं पौलस्त्वसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरं शत्रुघ्नेन हनुमता च भरते नासेवितं राघवं जयति जनकपुत्री लोकभरत्री नितान्तं जयति जयति रामः पुण्यपुञ्जस्वरूपः जयति शुभराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मज्ञाता अयोध्या। ओम अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवार्चनमनुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवी देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्म कृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारी पापहारी नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शंख मध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्रांकितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां गपोहति। अग्निष्टोम सहस्राणि वाजपेय शतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्य भक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना वह्निदग्ध्यास्तथैव च शालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणां तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं न च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वं सौख्यं ददाति च वासुदेवस्य चिह्नाति दृष्ट्वा पापः प्रमुच्यते। श्रीधर सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितः। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णां पीतरेखा च दृश्यते
छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तोरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाविन्दुर् हत्याकोटिविनाशनः तस्मात् सम्पूजये ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजान्मनुक्रमात् कोट्यो हि ब्रह्महत्यानां मगम्यागम्य कोटयः ताः सर्वानाशयमायन्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ विन्दुनिपातनात् अथ श्री तुलसी स्तोत्र जगद्धात्रे नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणि नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापदिभ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरे नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ते सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या न परं किञ्चिद् दैवतं जगति तले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ते सततं यतः अतस्तामर्चल्ये लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिने इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनेस्तुलसीदले तुलसी श्रीर्महालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया लक्ष्मी प्रिय सखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्ति मन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्
शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् यो धीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकं वैदेही मुखपद्मलुब्धमधुपं पौलस्त्वसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरं शत्रुघ्नेन हनुमता च भरते नासेवितं राघवं जयति जनकपुत्री लोकभरत्री नितान्तं जयति जयति रामः पुण्यपुञ्जस्वरूपः जयति शुभराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मज्ञाता अयोध्या। ओम अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवार्चनमनुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवी देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्म कृतपापानां प्रायश्चित्तं य इच्छते शालग्रामशिलावारी पापहारी नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शंख मध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्रांकितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां गपोहति। अग्निष्टोम सहस्राणि वाजपेय शतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना वह्निदग्ध्यास्तथैव च शालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणां तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं न च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वं सौख्यं ददाति च। वासुदेवस्य चिह्नाति दृष्ट्वा पापः प्रमुच्यते श्रीधर सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा।
पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितः शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णां पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तोरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाविन्दुर् हत्याकोटिविनाशनः तस्मात् सम्पूजये ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजान्मनुक्रमात् कोट्यो हि ब्रह्महत्यानां मगम्यागम्य कोटयः ताः सर्वा नाशयमायन्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ विन्दुनिपातनात् अथ श्री तुलसी स्तोत्रम् जगद्धात्रे नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणि नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापदिभ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरे नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ते सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या न परं किञ्चिद् दैवतं जगति तले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ते सततं यतः अतस्तामर्चल्ये लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिने इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनेस्तुलसीदले तुलसी श्रीर्महालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया लक्ष्मी प्रिय सखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः लभते सुतरां भक्ति मन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीर्हरिप्रिया तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच
शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकं वैदेही मुखपद्मलुब्धमधुपं पौलस्त्वसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरं शत्रुघ्नेन हनुमता च भरते नासेवितं राघवं जयति जनकपुत्री लोकभरत्री नितान्तं जयति जयति रामः पुण्यपुञ्जस्वरूपः जयति शुभराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मज्ञाता अयोध्या। ओम अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवार्चनमनुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवी देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छते शालग्रामशिलावारी पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां गपोहति। अग्निष्टोम सहस्राणि वाजपेय शतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना वह्निदग्ध्यास्तथैव च शालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणां तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्।
कृष्णे शिलातले यत्र सूक्ष्मं चक्रं न च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वं सौख्यं ददाति च वासुदेवस्य चिह्नाति दृष्ट्वा पापः प्रमुच्यते श्रीधर सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितः शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णां पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तोरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाविन्दुर हत्याकोटिविनाशनः तस्मात् सम्पूजये ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजान्मनुक्रमात् कोट्यो हि ब्रह्महत्यानां मगम्यागम्य कोटयः ताः सर्वा नाशयमायन्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ विन्दुनिपातनात् अथ श्री तुलसी स्तोत्र जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणि नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापदिभ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवं नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरेः नमस्तुलस्यतितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ते सुखं सर्वं स्त्रियो वैश्यास्तथा परे तुलस्या न परं किञ्चिद् दैवतं जगति तले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ते सततं यतः अतस्तामर्चल्ये लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिने इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनैस्तुलसीदले तुलसी श्रीर्महालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया लक्ष्मी प्रिय सखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयन्नरः
लभते सुतरां भक्ति मन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मी पद्मिनी श्रीर्हरिप्रिया तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।